श्री विष्णु सहस्रनाम स्तोत्र। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विधिर्वक्त्रादः पराशाद्धः परशतं विघ्नं निनघ्नति सततं विश्वक्षेणं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्री वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुर्युर्मानवा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवर्णमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सवैरच्चैन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं य परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वः पितः। अतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्दैवकी नन्दनः त्रिसामारदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अथ श्री विष्णु अथ ध्यानम्। क्षीरोदन्वत् प्रदेशे शुचिमणिविलसतैकतैर्मौक्तिकानां मालाकृप्तासनस्तः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः। भूपादो यस्य नाभिर्विरदरसूरनीलश्चन्द्रसूर्यौ च नेत्रे कर्णवासः शिरोद्धौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तःस्थं विश्वयस्य विश्वं सरनर खगो भोगी गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोतां सिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय बृहृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटिकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुतश्यामा मायताङ्क्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मणीं सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतबुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुभूतार्दिनिधिव्ययः संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्पष्टः स्थविष्टः स्थविरो ध्रुवः
अग्राहः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्यर्यः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्ध सर्वादिरच्युतः पुरुषाकपिरमेयात्मा सर्वयोगविनिसुतः वसुर्वसुर्मना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा विश्वभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यांगो वेदांगो वेदविद कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुर्मोघः शुचिसूर्जितः अतीन्द्रः संगरः संगो सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्योर्महाशक्ति महाधृतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महाधृदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिर्चेदमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विशुतात्मा सुरारिः गुरुर्गुरोत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवत्सरो वह्निरलिनो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदुग् विश्वभुग् विभुः सत्कर्ता शत्रुकृतः साधुर्जन्हुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट सृष्टकृच्छिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर धृतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत गावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः सृष्टेशः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानः प्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरारिदेवः पुरन्दरः अशोकस्तारणस्तारश्शूरः शौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महार्धिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान् सम्मितिं जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवान् विताशनः उद्भवक्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परार्धी परमस्पष्ट तुष्ट पुष्ट क्षुभिक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुदक्षजः ऋतु सुदर्शन कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारहस्त्रावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिविरणः सविष्ठो भूधर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षाम समीहनः यज्ञ इज्जो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुगोसः सुखदस्पृहद् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मिः सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः
भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः स्फुरो जित्पुरुषोत्तमः विनयो च सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्बोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति श्रीपद श्रीदशाध्यक्षो महाशृङ्ग कृतान्तकृत महावराहो गोविन्द सुषेण कनकांगदी गुहो गंभीर गहनो गुप्तचक्र गदाधरः वेदास्वांग्योजितः कृष्णो दृढ़ संकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तम सुधन्वाखण्ड परशुद्रारुणो द्रविणप्रदः दिवसृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगस्साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभांग शान्ति दस्रष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ति निवृत्तात्मा संक्षेप्ताशेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांबरः श्रीधः श्रीशः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीव्यान् लोकत्रयाश्रयः शक्ष संग शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उद्दीर्णः सर्वतः चक्षुरनिशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः आर्चिन्मार्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः कालनेमि निहावीरश्चौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालक कामी कामतकृतागमः अनिदृश्य विपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियं स्तोतं स्तुतिस्तोतारणप्रियः पूर्णः पुरोहिता पूर्ण पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुर्मनाहविः सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः सुरशेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पहा दर्पदो दुप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनेकः सवकः किं यत्पतत्पदनुमत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरहाविषमः शून्यो धूताशीलचलञ्चलः अमादिमादनो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो धन्य सत्यमेधाधराधरः तेजो वृषोधुतिधरः सर्वशस्त्रम्भुताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मुत्तिर्चतुर्बाहुश्चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्धः पर्जन्यः पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः नगरो दोदुम्बरोश्चत्व शाणुरान्ध्रनिषूदनः सहस्तार्चिः सप्तजीवः सप्तैधा सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कुचः शूलो गुणभुन्निर्गुणो महान् अधुतः स्वधुतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः श्यामः सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो धनो दण्डो दमयिता धर्मः अपराजितः सर्वसो नियन्ता नियमो यमः सात्वान् सात्विकः सत्य सत्य धर्मपरायणः अभिप्रायो प्रियायोः प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योतिर्सुरुचुरहितबुभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हृतभुग्भोक्ता सुखदोनेकजुग्रजः अनिर्वीर्णः सदामर्षि लोकधिष्ठानमद्भुतः सनातनमः कपिलः कपिरव्ययः स्वस्ति दस्वस्ति स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्र कुण्डली चक्री विक्रम निरुचित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पैशलो दक्षो दक्षिणः शमिणाम्बरः विद्यतमो वीतभयः पुण्यश्रवणकीर्तनः उत्तरायणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूप
स्वरूपोऽनन्तश्रीर्जितमन्युर्भापयः चतुरश्चो गभीरात्मा विदिशो व्यादिशो दिशः अनार्दि भृभुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मार्दे भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः उद्भगः सत्पथाचार प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भ्रुभुवसस्तरुस्तार सविता प्रतिपामहः यज्ञप्रतिर्यज्व यज्ञाङ्गो यज्ञवाहन यज्ञभृत् यज्ञभृत् यज्ञसाधनः यज्ञान्तकृत यज्ञगृहमन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानस्सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्खधन्वागदाधरः रथाङ्गप्राणिरक्षोभ्य सर्वप्रहणायुध ॐ नमः इति वनमाली कदीशाङ्खी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति भीष्म उवाच इतीदं कीर्तिनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यनामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽहमुत्रे च मानव वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्यात् शुकशूद्रसुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मात् अर्थार्थी चात्मनात् कामानुप्राप्नुयात् कामे प्रजार्थी चात्पुर्यात् प्रजां भक्तिमान् यः सदोत्थायो शुचि सद्गतमानसः सहस्रं वासुदेवस्य नाम्नां मेत प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोनु तत्तमम् न भयं क्वचिदाप्नोति वीर्य तेजस्व विन्दति भयत्य रोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाबद्धो मुच्येत बन्धनात् भयन्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेव श्रेयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरावादीन् भयं नैवोपजायते इमं स्तवमधीया न श्रद्धा भक्ति समन्वितः युज्येतात्मा सुख श्रान्ति श्रीधिति स्मृति कीर्तिभिः न क्रोधो न च मार्तस्य न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे धोस्तचन्द्रार्कनक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विद्युतानि महात्मनः ससुरासुरगन्धर्व सयोक्षोराक्षसं जगद्वेषे वर्ततेदं श्रीकृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवत्को नान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनमाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं सर्वमेतज्जनार्दनः एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रयोकान् व्याप्य भूतात्मा भुक्ते विश्वभुवः इवं स्तवमधि भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः शेह प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नमः इति अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासानां वासुदेवस्य भासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णुर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरुवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानने ॐ नमः इति ब्रह्म उवाच नमोस्तवन्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो ॐ नमः इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नितिर्मतिर्मम भगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम्यं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्तः
विष्णवा शिथिलाश्च भीतः घोरेषु च व्याधिषु वर्तमानः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्दत् सकलं परस्मै नारायणायति समर्पयामि इति श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्।